मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाजमुद्यासौ शुश्रूषेण्याः मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो न वदन्तु स्वाहा प्राणापादो मृत्योर्वापादं प्राणापादो मा वाहाशिष्ठं मयि मेधां मयि प्रजा मयि यज्ञस्तेजो ददातु मयि मेधां मयि प्रजां मयीन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्योऽभ्याजो ददातु स्वाहा आभेर्गेर्भेर्जगतो न भूरमाप्याज हरिवो वर्धमानः यदा स्तोत्रभ्यो महिगोत्रा रजासि भुजो अददेश्यां सन्त्वाशिञ्चामि युजुषा प्रजामायुद्धनं च स्वाहा षण्णो मित्रः वरुणः षण्णजन्ध्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायुं त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि।